ईश्वर परमकृष्ण सच्चिदानन्दविग्रह। अनादिरादिर्गोविन्द सर्वकारणकारणम्। चिन्तामणिप्रकरसद्मसुकल्पवृक्ष लक्षावृतेषु सुरभेरभिपालयन्तम्। लक्ष्मीसहस्रशतसम्भ्रमसेव्यमानं गोविन्दमादिपुरुषं तमहं भजामि। वेणुं कोणन्तमरविन्ददलायताक्षं बर्हार्वतं समसिताम्बुदसुन्दराङ्गं कन्दर्पकोटिकमनीयविशेषशोभं गोविन्दमादिपुरुषं।